ॐ श्रीजगदम्बार्पणमस्तु। श्रीमूकपञ्चशती मन्दस्मितशतकम्। सन्नामैकजुषा जनेन सुलभं संसूचयन्ती शनैः उत्तुङ्गस्य चिराधनुग्रहतरोः उत्पत्स्यमानं फलं प्रातं येन विकस्वरा कुसुमवत् प्रागल्भ्यमभ्येयुषी कामाक्षी स्मितचातुरी तव मम क्षेमङ्करी कल्पताम्। बध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्छिदे देहिनां कन्धर्पाघमतन्त्रमूलगुरवे कल्याणकेलीभुवे कामाक्ष्याः कणसारपुञ्जरजसे कामद्रुहश्चक्षुषां मन्दारस्तबकप्रभामदमुषे मन्दस्मितज्योतिषे सदृचे नवमल्लिकासुमनसां नासाग्रमुक्तामणेः आचार्याय मृणालकाण्डमगसां नैसर्गिकाय द्विषे स्वर्धुन्यासगयुध्वने हिमरुचेः अर्धासनाध्यासिने कामाक्ष्याः स्मितमञ्जरीधवलिमा अद्वैताय तस्मै नमः। कर्पूरद्युतिचातुरीमतितराम् अल्पीयसीं कुर्वती दौर्भाग्योदयं एव संविदधति दौशाकरीणां त्विषां क्षुल्लान्येव मनोज्ञमल्लिनिकरान् फुल्लानपि व्यञ्जति कामाक्ष्यां मृदुलस्मितां शूलहरी कामप्रसूरस्तु मे या पीनस्तनमण्डलोपरिलसत् कर्पूरलेपायते या नीलेक्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गततिषु व्यालोलहंसायते कामाक्ष्याः शिशरीकरोतु हृदयं सा मे स्मितप्राचुरी येषां गच्छति पूर्वपक्षसरणीं कौमुद्वतश्वेतिमा येषां सन्ततमारुरुक्षति तुला कक्ष्यां शरच्चन्द्रमागां येषां इच्छति कम्बुरप्यसुलभा मन्देव सत्प्रक्रियां कामाक्ष्यां ममतां हरन्तु ममते हासद्विषामङ्कुराः आशासीमसु सन्ततं विदधति नैषाकरीं व्याक्रियां काशान्नामभिमानभङ्गकलना कौशल्यमाबिभ्रति ईशान्येन विलोकिता सकुतुकं कामाक्षि ते कल्मष क्लेशापायकरी चकास्ति लहरी
मन्दस्मितज्योतिषाम् आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनं कन्धर्पस्य विभोर्जगत्त्रयजय प्राकट्यमुद्रानिधेः यस्याश्चामरचातुरीं कलयते रश्मिच्छटाचञ्चलां सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षि ते शम्भोर्या परिरम्भसम्भ्रमविदो नैर्मल्यसीमानिधिः गैर्वाणीव तरङ्गिनी कृतमृदु स्यन्दां कलिन्दात्मजां कल्माषीकुरुते कलङ्कसुषमां कण्ठस्थलीचुम्बिनीं कामाक्ष्याः स्मितकन्दली भवतु नः कल्याणसन्दोहिनी जेतुं हारलतां इव स्तनतटीं सञ्जग्मुषी सन्ततं गन्तुं निर्मलतां इव द्विगुणितां मग्ना कृपास्त्रोतसी लब्धुं विस्मयनीयतां इव हरं रागाकुलं कुर्वती मञ्जुस्ते स्मितमञ्जरी भवभयं मत्नातु कामाक्षि मे श्वेतापि प्रकटं निशाकररुचां मालिन्यमातन्वती शीतापि स्मरपावकं पशुपतेः सन्दुक्षयन्ती सदा स्वाभाव्यादधराश्रितापि नमताम् उच्चैर्दिशन्ती गतिं कामाक्षी स्फुटमन्दरा स्फुरतु नः त्वन्मन्दहासप्रभा वक्त्रश्रीसरसी जले तरलित ब्रोवल्लिकल्लोलिते कालिं नादधती कटाक्षजनुषा माधुव्रतिं व्यापृतिं निर्निद्रामलपुण्डरीककुहना पाण्डित्यमाबिभ्रती कामाक्ष्याः स्मितचातुरी मम मनः कातर्यम् उन्मूलयेत् नित्यं बाधितबन्धुजीवम् अधरं मैत्रीजुषं पल्लवै शुद्धस्य द्विजमण्डलस्य च तिरः कर्तारमप्याश्रितां या वै मल्यवती सदैव नमतां चेतः पुनीतेतरां कामाक्ष्या हृदयं प्रसादयतु मे सा मन्दहासप्रभा द्रुयन्ती तमसे मुहुः कुमुदिनी साहाय्यमाबिभ्रति यान्ति चन्द्रकिशोरशेखरवपुः सौदाङ्घने प्रेङ्कणं ज्ञानाम्भोनिधिवीचिकां सुमनसां कूलङ्कषां कुर्वती कामाक्ष्याः स्मितकौमुदी हरतु मे संसारतापोदयम्
काश्मीरद्रवधातुकर्धमरुचा कल्माषतां बिभ्रति हंसौघैरिव कुर्वती परिचितिं हारीकृतैर्मौक्तिकैः वक्षोजन्मतुषारशैलकटके सञ्चारमातन्वती कामाक्ष्यां मृदुलस्मितद्युतिमयी भागीरथी भासते कम्भोर्वंशपरम्परा इव कृपा सन्तानवल्ली भुवः संफुल्लस्तभका इव प्रसृमरा मूर्धाः प्रसादा इव वाक्पीयूषकणा इव त्रिपथगा पर्यायभेदा इव भ्राजन्ते तव मन्दहास किरणाः काञ्चीपुरी नायिके वक्षोजेघनसारपत्ररचना भङ्गीसपत्नायिता कण्ठे मौक्तिकहारयष्टिकिरण व्यापारमुद्रायिता ओष्ठश्रीनिकुरुम्बपल्लवपुटे प्रेङ्कत्प्रसूनायिता कामाक्षी स्फुरतां मदीयहृदये त्वन्मन्दहासप्रभा येषां बिन्धुरिवोपरि प्रचलितः नासाघ्रमुक्ता मणिः येषां दीन इवादिकण्ठमयते हारः करालम्बनम् येषां बन्धुरिवोष्टयोररुणिमा दत्ते स्वयं रञ्जनम् कामाक्ष्याः प्रभवन्तु ते मम शिव उल्लासाय हासाङ्कुरा या जाड्याम्बुनिधिं क्षिणोति भजतां वैरायते कैरवैः नित्यं या नियमेन याचयत ते कर्तुं त्रिनेत्रोत्सवम् बिम्बं चान्द्रमसं च वञ्चयति या गर्वेण सा तादृशी कामाक्षी स्मितमञ्जरी तव कथं ज्योत्स्नेत्यसौ कीर्त्यते आरूढारभसात् पुरः पुररिपोः आश्लेषणोपक्रमे या ते मातरुपैति दिव्यतटिनी शङ्काकरी तत्क्षणम् औष्ठौ वेपयति भ्रुवौ कुटिलयति आनम्रयज्ञाननम् तां वन्दे मृदुहासपूरसुषमाम् एकाम्रनाथप्रिये वक्त्रेन्दोस्तव चन्द्रिका स्मितततिः वल्गुस्फुरन्ती सतां स्याच्चेद्युक्तिमिदं चकोरमनसां कामाक्षि कौतूहलम् एतच्चित्रमहर्निशं यदधिकां येषा रुचिं गाहते बिम्बोष्टद्युमनिप्रभास्वपि च यद् बिम्बोकमालम्बति सादृश्यं कलयाम्बुधिर्वहति यत्
कामाक्षि मन्दस्मितं शोभामोष्टरुचाम्बविद्रुमभवाम् एतद्भिदां ब्रूमहे एकस्मादुदितं पुरा किल पभौ शर्वः पुराणः पुमान् एतन्मद्य समुद्भवं रसयति माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिका पत्रश्रीजुषिचञ्चलास्मितरुचः कामाक्षि ते कोमला सन्ध्यादीधितिरञ्चिता इव मुहुः सान्द्रादरज्योतिषा व्यालोलामलशारदा प्रशकल व्यापारमातन्वती क्षीरं धूरत एव तिष्ठतु कथं वैमल्यमात्रादिदं मातस्ते सगपाटवीतिमयतां मन्दस्मितैर्मञ्जुलैः किं चेयं तु भिदास्ति दोगनवशाद् एकं तु सञ्जायते कामाक्षि स्वयमर्तितं प्रणमताम् अन्यत्तु दुधूयते कर्पूरैरमृतैर्जगज्जननि ते कामाक्षि चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैः मुग्धस्मितश्रीरियं श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ्मम तापशान्तिविदये किं देवि मन्दायते मध्ये गर्भितमञ्जुवाक्यलहरी माध्वीझरी शीतला मन्दारस्तभकायते जननि ते मन्दस्मितांशुच्छटा यस्या वर्धयितुं मुहुर्विकसनं कामाक्षि कामद्रुगः वल्गुर्वीक्षणविभ्रमव्यतिकरः वासन्तमासायति बिम्बोष्टद्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्छटा कल्याणं गिरिसार्वभौमतनये कल्लोलयद्वाशु मे फुल्लन्मल्लिपिनद्दहल्लकमयी मालेवया पेशला श्रीकाञ्चीश्वरि मारमर्दितुः उरो मध्ये मुहुर्लम्भते बिभ्राणा शरदभ्रविभ्रमदशां विद्योतमानाप्यसौ कामाक्षी स्मितमञ्जरी किरति ते कारुण्यधारारसम् आश्चर्यं शिशिरीकरोति जगति आलोक्य चैनामहो कामं केलति नीलकण्ठहृदयं कौतूहलान्दोलितम् प्रेङ्कत्प्रौढकटाक्षकुञ्जकुहरेषु अत्यच्च गुच्छायितं वक्त्रेन्दुच्च विसिन्धुवीचिनिचये फेनप्रतानायितं नैरन्धर्यविजृम्भितस्तनतटे
नैचोलपट्टायितं कालुष्यं कबलीकरोतु मम ते कामाक्षि मन्दस्मितम् पीयूषं तव मन्तरस्मितमिति व्यर्थैव सापप्रता कामाक्षी ध्रुवम् ईदृशं यदि भवेत् एतद्गतं वा शिवे मन्दारस्य कतालवं न सहते मत्नाति मन्दाकिनीम् इन्दुं निन्दति कीर्तितेऽपि कलशी पातोऽधिनिर्ध्यायते विश्वेषां नयनोत्सवं वितनुतां विद्योततां चन्द्रमाः विख्यातो मदनान्तकेन मुकुटी मध्ये च सम्मान्यताम् आह किं जातमनेन हाससुषमाम् आलोक्य कामाक्षि ते कालङ्कीमवलम्बते खलु दशां कल्माषहीनोऽप्यसौ चेतशीतलयन्तु नः पशुपतेः आनन्दजीवातवः नम्राणां नयनाद्वसीमसु शरच्चन्द्रातपोपक्रमागां संसाराख्यसरोरुहाकर कलिकारे तुषारोत्कराः कामाक्षी स्मर कीर्तिबीज निकराः त्वन्मन्दहासाङ्कुरा कर्मौघाख्यतमः कचाकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमङ्करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुह द्वेषोद्घोषणचातुरीं इव तिरः कर्तुं परिष्कुर्वती कुर्युर्नः कुलशैलराजतनयी कूलङ्कषं मङ्गलं कुन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनं सन्तोषयन्तीश्वरम् कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः कम्रेण स्नपयस्व कर्मकुहना चोरेण माराघम व्याख्याशिक्षणदीक्षितेन विदुषाम् अक्षीणलक्ष्मीपुषा कामाक्षी स्मितकन्दलेन कलुष स्फोटक्रिया चुञ्चुना कारुण्यामृतवीचिका विहरन प्राचुर्यधुर्येण माम् त्वन्मन्दस्मितकन्दलस्य नियतम् कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनः प्रचलितः नैषाकरशीकरः किञ्च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका
बिभ्वो कोऽपि विडम्ब एव कुहना मल्लीमतल्लीरुचः दुष्कर्मार्कनिसर्गकर्कशमः सम्पर्कतप्तमिलत् पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूय व्यताम् आनन्दोदयसौधशृङ्ग पदवीम् आरोढुमाकाङ्क्षति नम्राणां नगराजशेखरसुती नाकालयानां पुरः कामाक्षी त्वरया विपत्प्रशमने कारुण्यधाराः किरन् आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहास एव तनुते नाते सुधाशीतलः कामाक्षी प्रतमानविभ्रमनिधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहास एव गिरिजे मुष्णातु मे किल्बिषं यं द्रष्टुं विहिते करग्रहभूमे शम्भोस्त्रपामीलितम् स्वैरं कारयति स्म ताण्डवविनोद आनन्दिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुग्धैर्द्रष्टुमशक्यम् एव मनसा मूढस्य मे मौक्तिकम् मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् ज्योत्स्नाकान्तिभिर्येव निर्मलतरं नैशाकरं मण्डलं हंसैर्येव शरद्विलाससमये व्याकोचमम्बोरुहं स्वच्छैर्येव विकस्वरैरुडुगणैः कामाक्षि बिम्बं तिवः पुण्यैर्येव मृदुस्मितैस्तव मुखं पुष्णाति शोभाभरम् मानग्रन्थिविधुन्तु धीनरभसाद् आस्वाद्यमाने नव प्रेमाढम्बरपूर्णिमा हिमकरे कामाक्षि ते तत्क्षणम् आलोक्य स्मितचन्द्रिकां पुनरिमाम् उन्मीलनं जग्मुषीं चेतशीलयते चकोरचरितं चन्द्रार्धचूडामणिः कामाक्षी स्मितमञ्जरीं तव भजे यस्याद्विषामङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कमङ्केशयः ऊर्ध्वं वीक्ष्य विकर्षति प्रसृमरान् उद्धामया शुण्ढया सूनुस्तेभिसशङ्कयाशु कुहना दन्तावलघ्रामणिः
गाढाश्लेषविमर्दसम्भ्रमवशाद् उद्धाममुक्ता गुण प्रालम्बे कुचकुम्भयोर्विगलिते दक्षद्विषो वक्षसि या सख्येन पिनयति प्रचुरया भासातधियां दशाम् सा मे केलतु कामकोटिहृदये सान्द्रस्मितां शुच्छटा मन्दारे तव मन्तरस्मितरुचां मात्सर्यम् आलोक्यते कामाक्षी स्मरशासने च नियतः रागोदयो लक्ष्यते चान्द्रेषु च महान् द्वेषाङ्कुरो दृश्यते शुद्धानां कथं ईदृशी गिरिसुते अशुद्धा दशा कथ्यताम् पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते माहेशैश्च जटाकलापनिगडैः मन्दाकिनी नह्यते शीतांशुः परिभूयते च तमसा तस्माद्धनेतादृशी कामाक्षी स्मितमञ्जरी तव वचः वैदग्ध्यम् उल्लङ्घति आशङ्के तव मन्दहासलहरी अन्यादृशीं चन्द्रिकाम् एकां रेषकुटुम्बिनी प्रतिपदम् यस्याः प्रभासङ्गमे वक्षोजाम्बुरुहेन ते रचयतः काञ्चिद्दशां कौट्मलीम् आस्याम्बोरुहमम्ब किञ्च क्षणकैः आलम्भते पुल्लताम् आस्तीर्णाधरकान्तिपल्लवचये पातं मुहुर्जग्मुषी मारद्रोहिणी कन्धलत्स्मरशर ज्वालावलिर्व्यञ्जति निन्दन्ते घनसारहारवलय ज्योत्स्नां मृणालानि ते कामाक्षी स्मितचातुरी विरहिणीर्यीतिं जगाहेतराम् सूर्यालोकविदो विकासमधिकं यान्ति हरन्ति तमः सन्दोहं नमतां निजस्मरणतः दोषाकरद्वेषिणी निर्यान्ति वदनारविन्दकुहरान् निर्धूतजाढ्यानृणां श्रीकामाक्षि तव स्निग्धद्युतिमयी चित्रीयते चन्द्रिका कुण्ठीकुर्युरमीकुबोधघटनाम् अस्मन्मनोमातिनीं श्रीकामाक्षि शिवङ्करास्तव शिवे श्रीमन्दहासाङ्कुराः ये तन्वन्ति निरन्तरं तरुणिम स्तम्भेरमग्रामणी कुम्भद्वन्द्वविडम्बिनी स्तनतटे मुक्ताकुताडम्बरम् प्रेकन्तशरदम्बुधा इव शनैः
प्रेमान्निलैः प्रेरिताः मज्जन्तो मन्धनारिकण्ठसुषमा सिन्धौ मुहुर्मन्तरम् श्रीकामाक्षी तव स्मितांशुनिकराः श्यामायमानश्रियः नीलाम्भोधरणैः ततयितः निर्निद्रयन्त्यञ्जसा